आपादमूलिपर्यन्तं गुरूणामाकृतिं स्मरेत् तेन विघ्नाः प्रणश्यन्ति सिद्धन्ति च मनोरथाः। अत्र उपस्थितान् विद्वद्वरान् सर्वान् सम्प्रणम्य यथामति किञ्चित् अनुवक्तुं प्रयते। तत्र एतावता प्रबन्धेन अदृष्टं तावत् सिद्धं। तर्हि अदृष्टं तावत् कार्यं चेत् अवश्यं साधनेन भवितव्यं। तत् साधनं किम् इत्युक्तौ कर्म इति वक्तव्यं। तर्हि अस्माकं वस्तुतः तर्हि अदृष्टमपेक्षते चेत् कर्म अपेक्षते इति सामान्यतः ज्ञानं वर्तते। अस्ति चेदपि एतादृश अदृष्टं प्रति इदं कर्म कारणमिति अस्माकं ज्ञानं नास्ति। तत् केन जायते इत्युक्तौ वेदेनैव जायते। तर्हि सः वेदः केन उक्तः इत्युक्तौ ईश्वरेण उक्तः इति आदाय एवं परम्परया ईश्वरसिद्ध्यति इति उक्तं। तत्र तदुपरि प्रश्नः भवति। तत्र नित्यनिर्दुष्टवेदेनैव धर्मादिसम्प्रदायः सम्भवति अथवा योगेन कर्मणा सिद्धाः ये कपिलादयः तैः उक्तरीत्या वा धर्मादिसम्प्रदायः स्यात्। तदर्थम् ईश्वरस्य अपेक्षा कुतः इति एवं रीत्या पूर्वपक्षे प्राप्ते तत्र कारिकारब्धा सिद्ध्यति इत्येव। एवं तदुपरि कारिका प्राप्ता। प्रमायाः परतन्त्रत्वात् सर्गप्रलयसद्भावात् तदन्यस्मिन् अनाश्वासात् न विधान्तरसम्भवः इति। प्रमायाः परतन्त्रत्वात् नाम वेदजन्यप्रमाया वर्तते तस्याः परतन्त्रत्वात् अवश्यम् आप्तोक्तत्वगुणायत्तता वक्तव्या। तर्हि सः आप्तः कः इत्युक्तौ ईश्वरः इत्यभिप्रायः। तत्र प्रमायाः परतन्त्रत्वात् इत्युक्तं। तर्हि प्रामाण्यम् उत्पत्तौ ज्ञप्तौ च परतः इति उक्तं। तत् कथमिति इतः परं साध्यते। आदौ उत्पत्तौ प्रामाण्यं परतः कथमिति साध्यते। प्रामाण्यं प्रमा ज्ञानहेत्वतिरिक्तहेत्वधीना कार्यत्वे सति तद्विशेषत्वात् इति अनुमानम्। अत्र उदाहरणं भवति अप्रमा उदाहरणम्। अत्र ज्ञानहेत्वति तत्र हेतुः कार्यत्वम् अप्रमायां वर्तते। एवं च तद्विशेषत्वं ज्ञानविशेषत्वमपि अप्रमायां वर्तते। एवं साध्यं नाम ज्ञानहेत्वतिरिक्तः दोषः भवति तदधीनत्वम् अप्रमायां वर्तते इति कृत्वा दृष्टान्ते समन्वयः भवति। अनेन अनुमानेन अवश्यं तत्र प्रमां प्रति गुणः कारणं ज्ञानहेत्वतिरिक्तः गुणः अपि कारणं भवति इति अवश्यम् अङ्गीकर्तव्यम् इति अनुमानेन साध्यते। तत्र नाम कार्यत्वं यदि नास्ति तदेव कार्यत्वं नास्ति चेत् तर्हि अनुमानं किं भवति इत्युक्तौ प्रमा ज्ञानहेत्वतिरिक्तहेत्वधीना तद्विशेषत्वादित्येव स्यात्। नास्ति ईश्वरस्तावत् एतावता न सिद्धः इति कृत्वा ईश्वरज्ञानमादाय व्यभिचारादिकम् उक्त्वा तत् वारणार्थं वक्तुं न शक्यते। तत्र व्याख्याने अग्रे गत्वा अप्रयोजशङ्का भवति। तत्र अप्रयोजशङ्कावारणार्थं कार्यत्वरूपहेतुरपेक्षते इति साधितं। कार्यत्वरूपहेतुः कार्यत्वरूपविशेषणमपेक्षते इति तत्र प्रतिपादितं। तस्मिन् ज्ञाने इत्युक्ते हेत्वधीनत्वं साध्यं नास्ति इति आदाय व्यभिचारस्य न भवतः नदृष्टं चेत् त्यजतु। यतः ज्ञानहेत्वतिरिक्तहेत्वधीनत्वम् इत्यस्ति किल तत्रापि कश्चन परिष्कारः अपेक्ष्यते। ज्ञानहेतुभिन्नहेतुना भवति इत्युक्तौ प्रमा ज्ञानहेतुभिन्नेन हेतुना भवति वा तत्र न सिद्धसाधनम् इत्येव। अतः किञ्चित् तत्र परिष्कारः अपेक्षितः। नाम सामान्यकारण कार्यत्वे सति ज्ञानविशेषत्वात् इत्युक्तौ तत्र तु कार्यत्वे इति विशेषणं व्यर्थम् इत्येव परिष्कर्तव्यं। ज्ञानसामान्यहेतु इत्युक्तौ ज्ञानं प्रति यानि कारणानि अपेक्षन्ते तत् भिन्नकारणत्वम् इति आदाय तत् कारणं गुणः इति आदाय कारणतावत् भिन्न जन्यमिति तर्हि तदुपरि प्रश्नः अस्माभिः अप्रमां प्रति दोषः अतिरिक्तता तत्र यदि केवलम् अतिरिक्तकारणजन्यत्वं यदि नाङ्गीक्रियते प्रमायां तथा सति प्रमा अप्रमा अनयोः भेद एव न स्यात्। कुतः प्रमा यया सामग्र्या प्रमा जायते तया एव सामग्र्या अप्रमापि जायते इति कृत्वा अप्रमापि प्रमा स्यात् इत्यापत्तिः। तदर्थं तत्र गुणजन्यत्वमपि अङ्गीकर्तव्यं। तस्मात् प्रामाण्यम् उत्पत्तौ परतः इति अभिप्रायः पूर्वक्षिणां।
तदुपरि उच्यते नास्ति अप्रमां प्रति अतिरिक्तः दोषः कारणं भवति इति अङ्गीकृतं तस्मात् तर्हि सामग्रीवैलक्षण्यं लभ्यते वैलक्षण्यात् अप्रमा प्रमा स्यात् इति आपादयितुं न शक्यते इत्युच्यते न अप्रमां प्रति दोषः कारणं प्रमां प्रति नाम प्रकृते अस्ति एवं वर्तते नाम प्रमात्वांशे एव तस्य उपयोगः वर्तते नाम ज्ञानं तु सामान्यकारणेनैव भवति तत्र प्रमात्वम् अपेक्षते चेत् गुणः अपेक्षते इति प्रमात्वे एव तस्य प्रयोजनं सामान्यकारणेन अवश्यं ज्ञानं जायते तत् एवं प्रमात्वमेव पक्षीकृतं अत्र श्वेतम् अत्र वासुदेवाचार्य अनेन तु प्रमा हेत्वधीना इति प्रयुक्तं कदाचित् प्रामाण्यं परतः इति प्रयुक्तं प्रयोगे कश्चित् विशेषः वर्तते प्रामाण्यं परतः इत्युक्तौ प्रामाण्यं नाम प्रमात्वं परतः न तस्य प्रत्ययः परस्मात् तत्र तावत् प्रयोज्यत्वम् अर्थः प्रमा इति कथनकाले तु जन्यत्वं वक्तुं शक्यते तत्रापि प्रमायाम् इति वासुदेवाचार्येण उक्तमस्ति तद्रीत्या प्राप्ताप्राप्तविवेकन्यायेन तत्र प्रमात्वे एव तत् सम्पाद्यत्वमस्ति प्रमात्वं हि गुणसम्पाद्यम् प्रमा एव पक्षीक्रियते तत्र प्रमात्वं तावत् गुणजन्यमिति अङ्गीक्रियते इति अङ्गीकृतं प्रमायाः परतन्त्रत्वात् भवतः सर्गप्रलय सम्भवात् इति खलु सद्भावात् इति श्रुतं सम्भवात् वदतु तत्र सामग्रीभेदः वर्तते इति कृत्वा अप्रमा प्रमा स्यात् इति आपादयितुं न शक्यते तथा सति तर्हि किं जातं दोषसत्त्वे अप्रमा दोषाभावे सति प्रमा इति जातं तर्हि ज्ञानसामान्यकारणं यद्यत् तदतिरिक्तः दोषाभावः अपि तत्र प्रमां प्रति कारणं भवति इति कृत्वा तर्हि ज्ञानहेत्वतिरिक्तहेत्वधीना एव भवति खलु इदानीम् इति प्रश्नः तत्र उच्यते अभाव अतिरिक्तः कश्चन भावः अस्माभिः प्रमां प्रति कारणत्वेन नाङ्गीक्रियते इति उच्यते तथा यदि इदं कदा स्यात् इत्युक्तौ यत्र सर्वत्र यदि भावरूपः एव यदि दोषः स्यात् तदा इदं युज्यते क्वचित् अभावरूपोपि दोषो भवति कुत्र इत्युक्तौ अस्माकं संशयः जायते संशयस्थले तु विशेषदर्शनाभावः तत्र दोषः भवति यदि अस्य दोषत्वं न भवति चेत् तथा सत्य अग्रे संशये एव न स्यात् तस्मात् अस्य दोषत्वम् अङ्गीकर्तव्यं तर्हि विशेषदर्शनाभावः दोषः तदभावः विशेषदर्शनरूपः तर्हि भावस्य कारणत्वं भवतापि अङ्गीकर्तव्यम् इति कृत्वा तर्हि अतिरिक्तभावकारणत्वमपि आयाति इति कृत्वा परतः इति अवश्यम् अङ्गीकर्तव्यम् इति प्रतिपादितं तदुत्तरम् अस्तु नाम प्रकृते प्रत्यक्षस्थले तथा अस्तु नाम किन्तु शब्दस्थले तावत् सर्वत्र भावरूपाः एव दोषाः भवन्ति यथा विप्रलिप्सादयः तेषाम् अभावः भवति चेत् स्वयम् अवश्यं स्वतः एव प्रामाण्यम् उत्पद्यते इति एवं प्रतिपादिते तथा सति किम् अनुमानस्थले तत्र भ्रमात्मकपरामर्शः दोषः भवति तत्सत्त्वे दोषः तदभावो नाम तदभावमात्रेण के अनुमितिः स्यात् इत्यापत्तिः तदर्थं किं वक्तव्यं तत्र गुणः कश्चन अपेक्षते सः परमात्मकपरामर्शः इति वक्तव्यं तत्सत्त्वेव अनुमितिर्जायते इति वक्तव्यं तर्हि यथा अङ्गीक्रियते तत्र तद्वत् प्रकृतेपि अङ्गीकर्तव्यम् इत्याशयः नास्ति प्रकृते गुणस्थले प्रकृते शब्दस्थले गुणाभावः एव स्वीक्रियताम्
तदग्रे तर्हि प्रकृते शाब्दबोधस्थले तावत् दोषाभाव एव कारणमिति अङ्गीक्रियते गुणजन्यत्वं तु नाङ्गीक्रियते इति चेत् तथैव मयापि आपादितुं शक्यते कथं प्रमां प्रति अप्रमां प्रति गुणाभावः कारणं दोषः न कारणमिति मयापि आपादितुं शक्यते इति प्रश्नः तस्मात् किं जातम् अन्ततो गत्वा गुणजन्यत्वम् अङ्गीकर्तव्यं प्रामाण्यं परतः इति एतावता प्रतिपादितं तदुत्तरं नास्ति इयं व्यवस्था पौरुषेयवाक्यस्थले अस्तु नाम किन्तु प्रकृते वेदस्तावत् अपौरुषेयः अपौरुषेयवाक्यस्थले गुणः नापेक्षते केवलं दोषाभावमात्रेण अत्र प्रमा जायते इति चेत् तद्वत् पुनः तुल्यमापादयितुं शक्यते तत्र प्रकृते वेदे एव गुणाभावः वर्तते गुणः नास्ति अन्यत्र तु गुणस्य कारणत्वम् अन्यत्र तु दोषस्य कारणत्वम् अस्तु नाम प्रकृते अप्रमां प्रति दोषः कारणं मास्तु गुणाभावस्य एव कारणत्वमस्तु इति तुल्यमापादयितुं शक्यते स्पष्टमुच्यते अपौरुषेयवाक्ये दोषाभावेव कारणं गुणस्य कारणत्वं नास्ति गुणाभावस्य सत्वात् गुणाभावस्य सर्वत्र अप्रामाण्यमपि स्यात् इत्यापत्ति अप्रामाण्य दोष नाम अत्र दोषः वस्तुगत्या अप्रामाण्यापत्तिः वक्तुं न शक्यते कुतः इत्युक्तौ दोषः नास्ति अन्यत्र दोषसत्त्वेपि प्रकृते दोषाभावेपि अप्रामाण्यापत्तिः कुतः इत्युक्तौ गुणाभावमादाय यथा भवता गुणः नास्ति चेदपि केवल दोषाभावमादाय प्रमा इति आपादितं तद्वत् दोषः नास्ति चेदपि प्रकृते गुणाभावः अस्ति इति कृत्वा अप्रामाण्यं स्यात् इति आपादितुं शक्यते नास्ति तत्र प्रमां प्रति दोषाभाव एव कारणं गुणः अन्यथा सिद्धः इति मया उच्यते इति चेत् तुल्यम् आपादनं नाम अत्र दोषः अन्यथा सिद्धः गुणाभाव एव कारणम् इत्युच्यते तथापि प्रमां प्रति गुणस्य कारणत्वं नास्ति इत्युच्यते कुतः इत्युक्तौ गुणः किं करोति तत्र दोषोत्सारणं करोति दोषोत्सारणे सति दोषाभावरूपसामग्री लभ्यते तेन अग्रे प्रमा जायते इत्येवं वक्तुं शक्यते तस्मात् प्रमां प्रति गुणस्य कारणत्वं नास्ति इति चेत् तत्र उच्यते तुल्यमापादनं तत्रापि दोषस्यापि गुणोत्सारणं प्रति कारणत्वात् गुणोत्सारणप्रयुक्तः तर्हि दोषः अपि गुणोत्सारणं करोति गुणाभाव एव तत्र अप्रमां प्रति कारणमस्तु दोषस्य कारणत्वं मास्तु इति तुल्यमापादयितुं शक्यते तदेव आपादनम् अग्रे अस्ति इति अग्रे आपादनमस्ति तदेव आपादनं वेदे प्रयोजकोऽपि नास्ति तस्मात् वेदे प्रामाण्यमपि न स्यात् अप्रामाण्यमपि न स्यात् इत्येव आपादनं क्रियते तस्मात् वेदे प्रामाण्यमपि न स्यात् अप्रामाण्यमपि न स्यात् इत्यापत्तिः तदर्थं किं वक्तव्यं यथा प्रवृत्तिनिवृत्तिं प्रति द्वेषः इच्छा च कारणमिति अङ्गीक्रियते तत्र प्रवृत्ति यत्र प्रवृत्तिर्जायते तत्र इच्छा वर्तते द्वेषाभावः वर्तते यत्र निवृत्तिर्जायते तत्र द्वेषः एवञ्च इच्छाभावश्च वर्तते तत्र इच्छाभावद्वेषाभावयोः कारणत्वम् अनङ्गीकृत्य तत्र प्रवृत्तिनिवृत्तिं प्रति केवलम् इच्छाद्वेषयोरेव यथा कारणत्वम् अङ्गीकृतं तद्वत् प्रकृतेपि अप्रमा अपेक्षते चेत् दोषः कारणं प्रमा अपेक्षते चेत् गुणः कारणमिति अङ्गीक्रियताम् तस्मात् किं जातं प्रामाण्यं परतः इति एवं व्यवस्थापितं तदुत्तरं वेदस्तावत् वस्तुतस्तु अपौरुषेयः इति कृत्वा तत्र दोषाः एव न वर्तन्ते इति कृत्वा वेदः प्रमाणम् अपेतवक्तृदोषत्वात् इत्यनुमानेन वेदस्य तावत् प्रामाण्यं सिद्धं तर्हि अत्र प्रामाण्य प्रयोजकाकाङ्क्षा भवति तत्र किं प्रयोजकम् इति चेत् वस्तुतस्तु अत्र गुणः न वर्तते गुणः नास्ति चेदपि अत्र प्रामाण्यं तावत् सिद्धं तर्हि अत्र गतिकल्पना कथम् इत्युक्तौ दोषाभावरूपकारणेनैव तत्र प्रमा उत्पद्यते इति अवश्यम् अङ्गीकर्तव्यम् इत्याशयः तथा सति मयापि वक्तुं शक्यते अत्र अनुमाने सत्प्रतिपक्षरूपदोषः आपाद्यते वेदः अप्रमाणम् अपेतवक्तृदोषत्वात् इत्यनुमानेन अत्र पुनः सत्प्रतिपक्षरूपदोषः भवति खलु क्षम्यताम् अपेतवक्तृगुणत्वात् इति हेतुना इत्यनुमानेन तत्र सत्प्रतिपक्षरूपदोषः भवति इत्युक्तौ नास्ति इदम् अनुमानमेव नास्ति इत्युच्यते अस्माभिः अनेन किं क्रियते वेदः अप्रामाण्यशङ्कामात्रम् अस्माभिः निवार्यते अनेन अनुमानेन वेदः अप्रामाण्यं भवितुं नार्हति अपेतवक्तृदोषत्वात् इत्यनुमानेन अस्माभिः अप्रामाण्यशङ्का निवारणमात्रं क्रियते प्रामाण्यं साध्यते चेत् तदुक्तरीत्या सत्प्रतिपक्षरूपदोषः स्यात् किन्तु अस्माभिः अप्रामाण्यशङ्कामात्रम् अत्र अनेन अनुमानेन निवार्यते इति कृत्वा सत्प्रतिपक्षरूपदोषो नास्ति इति उच्यते चेत् तद्वत्
प्रकृते आप्तोक्तत्वरूपगुणाभावात् पुनः मया अप्रामाण्यम् आपादितुं शक्यते। तथा नास्ति। मीमांसकैः वेदस्य स्वतः प्रामाण्यम् उच्यते। अप्रामाण्य शंका निवारणम् अपेतभक्तदोषत्वात् इति अनुमानेन क्रियते। तथा नैयायिकेन कर्तुं शक्यते वा? वेदः स्वतः प्रमाणम्। वेदः स्वतः प्रमाणम्। अप्रामाण्य शंकायां जातायाम् अपेतभक्तदोषत्वात् वेदः प्रमाणमेव। नाम नैयायिकानां मते वेदास्तावत् उत्पन्नाः वेदाः इत्यङ्गीक्रियन्ते। आप्तोक्तत्वात् प्रमाणं भवति। तर्हि अपेतवक्तृदोषत्वं रूपहेतुमादाय अत्र नैयायिकरीत्या अप्रामाण्यं साधयितुं न शक्यते। तत्र अत्र साधनीयं चेत् वेदः प्रमाणम् आप्तोक्तत्वात् इत्यनुमानेन प्रामाण्यं साधनीयं। तदेव परमसिद्धान्तं स एव। अप्रामाण्य शंका निवर्तनं कर्तव्यं। तदेव मीमांसकैः क्रियते। तैस्तु प्रामाण्यं स्वतः एव स्वीक्रियते। वेदः प्रमाणम्। तर्हि तस्मात् तुल्यं वेदः प्रामाण्यमपि नास्ति इति तस्मात् तुल्यम् आपादनं वेदः अप्रमाणं भवितुम् अर्हति अपेतवक्तृगुणत्वात् इत्यनुमानेन पुनः वेदस्य अप्रामाण्यशङ्का स्यात्। तदर्थं तर्हि किं वक्तव्यं? तस्मात् अवश्यं गुणजन्यत्वम् अङ्गीकर्तव्यं। प्रकृते च सः गुणः कः इत्युक्तौ आप्तोक्तत्वमेव। सः आप्तः ईश्वरः इति सिद्ध्यति इति एवं रीत्या उत्पत्तौ प्रामाण्यं परतः इति प्रतिपादितं। तत् इतोपि दशनिमेषः ज्ञप्तौ परतः ज्ञप्तौ तु महान् अस्ति। अग्रे ज्ञप्तौ प्रामाण्यं परतः इति साध्यते। प्रामाण्यं परतः गृह्यते अनभ्यासदशायां सांशयिकत्वादित्यनुमानम्। अत्र इदं प्रथमतः प्रामाण्यं उत्पत्तौ इत्यस्य कोऽर्थः गृह्यते। नाम प्रामाण्यं कथम् उत्पद्यते नाम कथं गृह्यते इति आदाय प्रामाण्यं केन गृह्यते इति आदाय प्रामाण्यं परतः स्वतः प्रामाण्यं स्वतः ज्ञायते इति तस्य अर्थः। स्वाश्रय विषयक ग्रहजनक सामग्रीजन्य ग्रह विषयत्वम् इति स्वतः उच्यते। अर्थः कः? नाम सामान्यतः कोऽपि लौकिकः पृच्छति। नाम स्वतः इत्यस्य अनुव्यवसायेन प्रामाण्यं गृह्यते इत्याशयः। ज्ञानविषयकं ज्ञानं प्रामाण्यविषयकं भवति। तावद्दूरं मास्तु। ज्ञानविषयकज्ञानं सर्वं यदि स्वगत अप्रमात्व अविषयकं भवति तर्हि अवश्यं स्वनिष्ठं ज्ञानत्वमिव प्रमात्वमपि विषयीकरोति। तर्हि अत्र अनभ्यासशायां सांशयिकत्वादिति इदं जलमिति ज्ञानं जातं तत्र ज्ञानोत्तरं वस्तुतः इदं जलमिति ज्ञानं प्रमाणं न वा इति वस्तुगत्या संशयः जायते। सः संशयः भवन्मते न स्यात्। कुतः इत्युक्तौ प्रामाण्यस्य गृहीतत्वात्। यथा ज्ञानं गृहीतं चेत् तत्र ज्ञानत्वमपि गृहीतं तर्हि इदं ज्ञानं न वा इति तत्र संशयः न जायते। तर्हि इदं जलमिति ज्ञानोत्तरं तत्र प्रामाण्यमपि यदि गृह्यते तर्हि इदं जलज्ञानं प्रमाणं न वा इति संशयस्य अवकाशो नास्ति इति उच्यते। तस्मात् इदं ज्ञानम् इदं जलज्ञानं पक्षः एवं प्रमात्वं साध्यम्। अनभ्यासदशायां सांशयिकत्वा इति हेतुर्वा? नाम पक्षे हेतुरेव नास्ति खलु इदानीं संशयस्य अवकाशः एव नास्ति। मया सामान्यतः पृच्छ्यते। इदं जलज्ञानं पक्षः प्रमात्वं साध्यम् अनभ्यासदशायां सांशयिकत्वा इति खलु मूले अस्ति। तर्हि तावान् हेतुर्वा? साध्यं प्रमात्वं केवलं प्रमात्वं साध्यम्। अनभ्यासदशायाम् इति तु पक्षविशेषणं वा हेतुविशेषणं वा? पक्षविशेषणमेव। कुतः हेतुविशेषणं नास्ति? नाम अभ्यासो नाम आवृत्तिः प्रकृते एवञ्च प्रकृते च ज्ञानसजातीयं ज्ञानमिति वक्तव्यं। ज्ञानसजातीयज्ञानोत्पत्तिः इति वक्तव्यम्। आवृत्तिर्नाम अभ्यासो नाम आवृत्तिः प्रकृते च ज्ञानसजातीय अनवधृतप्रामाण्यं यत् ज्ञानं तत्सजातीयज्ञानान्तरम् अभ्यासः। अनवधृतप्रामाण्यकज्ञानसजातीयज्ञानम् अभ्यासः तदभावदशायां नाम अवधृतप्रामाण्यज्ञानसजातीय ज्ञानदशा ज्ञान अनवधृत इति परन्तु इदं वदतु अत्र पक्षविशेषणं वा साध्यविशेषणं? पक्षविशेषणं। कुतः साध्य हेतुविशेषणं कुतः नास्ति?
केवलं सांशयिकत्वात् इत्युक्तौ सांशयिकत्वात् इत्युक्तौ अभ्यासदशापन्नज्ञाने तत्र अभ्यासदशा संशयजनकत्वम् अन्यत्रापि अस्ति प्रमात्वं साध्यं किल प्रमात्वाभाववति अन्यत्रापि सांशयिकत्वं नाम संशययोग्यत्वं संशयजनकत्वम् अन्यत्रापि अस्ति एवम् अतः अनभ्यासदशापन्न एवम् तद्दत्तेपि तस्य परिहारकम् अनभ्यासदशायां सांशयिकत्वात् इत्युक्तेपि अन्यत्रापि अनभ्यासदशायां सांशयिकत्वम् केवलं सांशयिकत्वं यत्र यत्र वर्तते तत्र तत्र मया अन्यथा उक्तम् अनभ्यासदशायां सांशयिकत्वादिति अनभ्यासदशायां सांशयिकत्वादि इत्युक्तौ का अनुपत्तिः ग्रन्थे नास्ति मयापि दृष्टं नास्ति इति मन्ये पक्षविशेषणम् इत्येव वदन्ति अस्तु सांशयिकत्वं तदेव सांशयिकत्वं संशयविषयत्वं संशयविषय संशयविषयत्वं अन्यत्रापि अस्ति अनन्तरं भागासिद्धिवारणार्थं विशेषणं कथं भवति इति पृष्टं कृत्वा पक्षविशेषणत्वम् इति परिवसेनं कृतं व्याख्याने तदेव वक्तव्यं तत्र अग्रे वर्तते अत्र द्वितीयपुटे एतदेव कृतमस्ति तत्र अनभ्यासदशापन्न ज्ञाने सांशयिकत्वात् अनभ्यासदशापन्न विशेष्यक अनभ्यासदशापन्न ज्ञान विशेष्यक संशय विषयत्वात् संशय विशेष्यत्वात् तदानीमपि असिद्धिर अवशिष्टा एव यदि प्रामाण्यम् इति सामान्यं पक्षः नहीं तथा नास्ति प्रामाण्यविशेषः एव पक्षः अतः पक्ष इदं जलज्ञानम् इदं जलज्ञानं परतो ज्ञायते तत्र इदं जलमिति ज्ञानं पक्षः साध्यते अस्तु एतद् विषये उपरि एवं अत्र अनवस्थायाः वारणं कृत्वा गच्छतु अग्रे परिशेषात् तु स्वतः इति सिद्ध्यति इति आशङ्क्य तत्र पूर्वपक्षिणां नाम एवं परत इदं प्रामाण्यं यदि परतः इति उच्यते तर्हि अनवस्थाद्वयं भवति नाम फलमुखी अनवस्था एवञ्च कारणमुखी अनवस्था इति तर्हि फलमुखी अनवस्था कथम् इत्युक्तौ अनिमित्या प्रामाण्यं गृह्यते अनिमितो प्रामाण्यं केन गृह्यते इत्युक्तौ अनिमित्यन्तरेण इति आदाय फलमुखी अनवस्था स्यात् एवञ्च कारणमुखी अनवस्था तत्र लिङ्गं तावत् निश्चितमेव तत्र अनुमापकं भवति तर्हि लिङ्गज्ञाने तत्र अस्माकं प्रामाण्यनिश्चयः अपेक्षते तत्तु लिङ्गान्तरेण इति आदाय पुनः कारणमुखी अनवस्था स्यात् इति आपादनद्वयं तत्र फलमुखी अनवस्था एवं वारिता तत्र अनुमित्या प्रामाण्यं विषयीक्रियते अनुमितौ प्रामाण्यम् अवश्यवेद्यम् इति अस्माभिर्नाङ्गीक्रियते इति प्रामाण्यस्य अवश्यज्ञेयत्वाभावात् इति अवश्यवेद्यत्व अनभ्युपगमात् इति वर्तते तर्हि तत्र अनुमितौ प्रामाण्यस्य अवश्यवेद्यत्वम् अस्माभिः नाङ्गीक्रियते इदं यदि भवता यदि नाङ्गीक्रियते मीमांसकैः यदि नाङ्गीक्रियते तथा सति तत्र प्रामाण्यं गृहीतं तत्र तादृशज्ञाने प्रामाण्यं केन इत्युक्तौ ज्ञानान्तरेण इति वक्तव्यं तत्र इदम् अयङ्घटः इति ज्ञानं जातं तदुत्तरं तद्गतं प्रामाण्यं ज्ञानान्तरेण गृहीतं तत्र ज्ञाने विद्यमानं प्रामाण्यं केन गृहीतम् इत्युक्तौ तेनापि ज्ञानान्तरेण इति वक्तव्यं एवं प्रामाण्यज्ञाने प्रामाण्यं केन इत्युक्तौ ज्ञानान्तरेण अनुव्यवसाये प्रामाण्यं पुनः ज्ञानान्तरेण इति आदाय पुनः अनवस्था स्यादेव भवन्मते तस्मात् तत्र गुरुमते कथम् उक्तं नास्ति तत्र उच्यते गुरुमते स्वयं प्रकाशत्वम् अङ्गीक्रियते स्वयं प्रकाशत्व विषयक ज्ञानम् आदाय अनवस्था ज्ञानं स्वप्रकाशम् इति किल विषयव्यवस्था न स्यात् इति विस्तरे व्याख्यातम् कथम् उच्यतां तद्वति तत्प्रकारकत्वं गृहीतं वा न वा इति शङ्का भवति पुनः
तत्र तद्वितप्रकारं किञ्चित् अन्यद् वक्तव्यं तत्र तद्वितप्रकारं नाम किम् इति एवं रीत्या एव गच्छति तथा विषयव्यवस्था मया एवं परन्तु नाम वस्तुगत्या तादृश अन्वयवसायेनैव तद्गतं प्रामाण्यं गृहीतम् इति उच्यते वस्तुगत्या किन्तु ज्ञानान्तरेण गृहीतम् इति नाशयः स्वगतं प्रामाण्यं स्वेनैव गृहीतम् इति वस्तुतः उच्यते मया एवं गृहीतमिति मन्ये स्वप्रकाशत्वम् इदस्ति ज्ञाननिष्ठं स्वप्रकाशत्वं तत् तत् किं भवति तत् स्वतः नास्ति तत् स्वतः न गृह्यते तदर्थं ज्ञानान्तरम् अपेक्षितम् इति रीत्या अस्ति इति मन्ये व्याख्याने पश्यन्तु विषयानवस्थानं तदेव याथार्थ्यप्रकारकत्वम् इति तैः स्मर्यते याथार्थ्यं तत्र अस्ति याथार्थ्यविशिष्टता सत्यं वदामि सत्यं तत्र वासुदेवाचार्य अयं कश्चन भेदः वर्तते मीमांसकमते नैयायिकमते च कश्चन भेदः मया गृहीतः नैयायिकमते तावत् कश्चन अंशः अधिकतया प्रामाण्ये घटकः इति स्वीक्रियते मीमांसकास्तावत् अन्ये ये वादिनः तद्वत्वांशः यः वर्तते स एव अंशः प्रामाण्ये मुख्यः इति ते वदन्ति अतः यदि ज्ञानं स्वविषयकं भवति नाम कोऽर्थः मेयविषयकं मातृविषयकं मितिविषयकं भवति इत्युक्तौ तदपेक्षया अन्यत् किञ्चित् प्रमात्वं तत्र विषयः तैः न स्वीक्रियते अत्र विस्तरे एवं लिखितमस्ति घटज्ञाने घटांशे यत् प्रामाण्यमस्ति तदेव ज्ञानं गृह्णाति तर्हि तत्र विद्यमानं प्रमात्वमपि तत्र विद्यमाने प्रमात्वमपि प्रामाण्य अपेक्षितमस्ति प्रमात्ववति प्रमात्वप्रकारकत्वम् इति रूपं तर्हि तत्र प्रमात्वति प्रमात्वकत्वं पुनः प्रमात्वति तथा ज्ञानान्तरेण तत्र प्रमात्वे इदं मया गृहीतमस्ति बहुदुक्तरीत्या प्रमात्वविशेष्यक प्रमात्वत्ववद्विशेष्यक प्रमात्वत्वप्रकार प्रमात्वत्ववद्विशेष्यक प्रमात्वत्व एवं किल तादृशं किल प्रमात्वे यत् प्रमात्वं तावदेव अस्तु परन्तु इदं तु मम निश्चितमस्ति मीमांसकमते भिन्नतया तैः किं कश्चन औच्छेदकभावो वा तर्हि भवन्मतेपि अनवस्था स्यात् तस्मात् तत्र प्रामाण्यम् अवश्यवेद्यम् इति भवतापि नाङ्गीकर्तव्यं तथा अस्ति अनवस्था न भवति इति फलमुखी अनवस्था वारिता अग्रे लिङ्गमुखी नाम कारणमुखी अनवस्थाम् उपपाद्य लिङ्गं निश्चितमेव गमकम् इत्यादिकं वर्तते तदुत्तरं तर्हि कारणमुखी अनवस्था कथं वार्यते कारणमुखी अनवस्था तत्र पुनः तेषामुपरि नाम मीमांसकानामुपरि आपाद्यते परामर्शान्तरापेक्षः वर्तते परामर्शः कश्चन वर्तते तद्गतप्रमात्वं तु परामर्शान्तरेण ग्राह्यम् अनवस्था भवति किल तत्र कथं वारणं तत्र कारणमुखी अनवस्था तु एवं वार्यते लिङ्गज्ञानं प्रत्यक्षात्मकम् इति अङ्गीक्रियते प्रत्यक्षं चेत् तत्र चक्षुरिन्द्रियेण तज्जायते चक्षुरिन्द्रियं तावत् स्वरूपसत्कारणं भवति ज्ञातं सत्कारणं न भवति तस्मात् कारणमुखी अनवस्था न भवति तत्र ग्रन्थकाराणां समाधानं वर्तते वेदनित्यत्वमेव नैव सिद्ध्यति इति वेदनित्यत्वम् असिद्धं कथम् इत्युक्ते वेदः नाम वर्णसमूहः एव नान्यः वर्णाश्च स्वयम् अनित्याः वर्तन्ते